मित्राणि नमः संस्कृताय स्वागतमस्ति कृतां भवतीनां च सुधर्मं श्रोतम् साम्प्रतं सुधर्मान् श्रूयन्ताम् तुरंगे युद्धस्तरे रक्षणकार्यः नवदेहली प्रधानमंत्री नरेंद्र मोदी सोमवासरे उत्तराखण्डस्य मुख्यमन्त्रिणं पुष्कर सिंह धामी वर्यं दूरवाण्यां सुरंगे स्थितानाम् एकचत्वारिंशत् कर्मकराणां रक्षणकार्यविषये अभाषत। प्रधानमंत्री श्रमिकानां सुरक्षितया बहिः आनेतुं केंद्र सर्वकार द्वारा आवश्यक परिरक्षणोपकरणानि तथा संसाधनस्य उपलब्धिः कृता वर्तते इति अवदत्। अन्ताराष्ट्रीय सुरंग तथा भूमिगत स्थल एसोसिएशन नाम्ना संस्थायाः अध्यक्षः अर्नाल्ड डिक्स दुर्घटनास्थलम् आगत्य तत्र सुरक्षायाः अभियाने निरतान् जनान् उद्दिश्य स्वसूचनाम् अदत्। राष्ट्रीय राजमार्ग तथा संरचना विकास निगम लिमिटेड इति संस्था सुरक्षान्तरं चिलक्यारा छोर इति स्थले सुरंग कार्यम् अनुवर्तयति। सेना सदस्याः सुरक्षिततया कर्मकरान् बहिः आनेतुं पेटिकां सज्जीकृतवन्तः। श्रोतारः अग्रे सरामः। हिंदू धर्मस्य प्रेरणा वाशिंगटन अमेरिका राष्ट्राध्यक्ष स्थानाय स्पर्धितुं हिंदू धर्मेव मह्यं प्रेरणां ददाति इति स्पर्धालुः श्री विवेक रामस्वामी उक्तवान्। हिंदू धर्मो मह्यं नैमिकोत्तरदायित्वम् अवगन्तुं स्वातन्त्र्यं ददाति इति च सोऽब्रवीत्। अहं परमात्मनोऽस्तित्वे विश्वासं दधामि। परमात्मा अस्मान् सर्वान् स्वोद्देश्यं प्रेषितवान् भूलोके। तस्य उद्देश्यस्य सफलीकरणं कर्तव्यं। परमात्मा सर्वेषु अस्मासु वसति इति हेतोः वयं सर्वे समानाः। संप्रदायस्थे कुटुम्बे जातः माता पितरौ पूज्यो। विवाहः पवित्रबन्धः। विवाहात् प्राक् संयम आवश्यकः इति अहं दृढं विश्वसिमि इति च स उक्तवान्। श्रोतारः अग्रे सरामः। विश्वसुंदर नगरी अयोध्या लखनऊ उत्तर प्रदेशस्य देवालय नगरी अयोध्या 24,200 वर्षावधौ विश्वस्य अत्यन्तं सुंदर नगरी भविष्यति। श्रीराम मंदिरस्य निर्माणेन सह अयोध्यायां 30 कोटि 23,900 रूप्यकाणां व्ययेन 20 अभिवृद्धि योजना प्रगतो वर्तन्ते। अयोध्या मंडलस्य अधिकारी नीतीश कुमारो वदत्। अयोध्यां विश्वस्य सुन्दर नगरकरणस्य लक्ष्येन सह क्रियमाणाः सर्वयोजनाः 24,200 वर्षावधौ पूर्णताम् एष्यन्ति। एतेषां मध्ये श्रीराम अन्ताराष्ट्रीय विमानस्थानकस्य अभिवृद्धिः प्रमुखा सति। 1,अधिक 8 मध्ये कार्यं प्रवर्तते। श्रोतारः अग्रे सरामः। चंद्रलोकस्य मृत् भुवं नवदेहली चंद्रस्य उपरि विद्यमानं मृत न्यादर्शं संगृह्य भुवम् आनयन भारतीय बाह्याकाश संशोधना संस्थाया अग्रिमा योजना। चंद्रयान तृतीयस्य अवतरणं चंद्रस्य स्पर्शे कृते शिवशक्ति केन्द्रे मृदा न्यादर्शस्य संग्रहं कर्तुं निश्चितम्। अस्मिन् वर्षे सितंबर मध्ये एदं प्रथमतया प्राय भुवः समीपस्थेन क्षुद्रग्रहेण वेणुनामकेन न्यादर्शं स्वीकर्तुम् अमेरिकायाः बाह्याकाश संशोधना संस्था यशस्विनी अभवत्। नासायाः ओसिरिस रेक्स बाह्याकाश नौका न्यादर्शं संगृह्य 7 वर्षाणां प्रयाणं स्थगयित्वा भूमेः वातावरणं पुनः प्राविशत्। तथैव चन्द्रस्य शिलायाः मृदो वा न्यादर्शं संगृह्य भुवम् आनेतुम् इसरो प्रयत्नं करिष्यति। एतत् योजनायै लूनार सैंपल रिटर्न मिशन इति अभिधानं कृतं। श्रोतारः अग्रे सरामः। 54तम चलचित्रोत्सवः गोवा अन्ताराष्ट्रीय चलचित्रोत्सवः 20 दिनाङ्के सोमवासरे आरब्धः। बम्बोली
श्याम प्रसाद मुखर्जी अंतः क्रीडाङ्गणे आयोजिता वर्तते। 20 दिनाङ्कतः 28 दिनाङ्कपर्यन्तं नवदिनेषु कार्यक्रमाः प्रचलिष्यन्ति। अस्मिन् कार्यक्रमे 70 अधिक 200 चलच्चित्राणि प्रदर्शनं भविष्यन्ति। केन्द्र सूचना तथा प्रसारण मंत्री श्री अनुराग सिंह ठाकुर वर्यः कार्यक्रमम् उद्घाटयति। श्रोतारः अग्रे सरामः। कुलीना विशेषोपानयनम्। अहमदाबाद ऑस्ट्रेलियां विरुद्ध विश्वान्तिम चषक स्पर्धायां पराजित वेदनायाम् अपि विराट कोहली ऑस्ट्रेलिया गणनायकाय जर्सी उपायनं प्रादात्। श्रोतारः अग्रे सरामः। भारत ऑस्ट्रेलिया देशयोः द्विपक्षीय संवादः नवदेहली। रणनीतिक विषये भारतस्य रक्षा मंत्री श्री राजनाथ सिंह तथा विदेश मंत्री डॉक्टर एस जयशंकर नवदेहल्याम् ऑस्ट्रेलियायाः रक्षा मंत्रिणा रिचर्ड मार्लेस तथा विदेश मंत्रिणा पेनी वोंग वर्येण सह द्वितीय भारत ऑस्ट्रेलिया वार्ताम् अकुर्वन्। सभायां समररक्षा सुरक्षा च संबंध विषये व्यापक चर्चा आसीत्। अस्यां सभायां डॉक्टर जयशंकर वर्य ऑस्ट्रेलियायाः समकक्ष व्यापक रणनीतिकस्य संविभागतायाः विषये मन्त्रिस्तरीय संवादम् अकरोत्। अग्रे सरामः। भारतं 4 ट्रिलियन आर्थिक शक्तियुतम्। नवदेहली। प्रतिवर्षं बलयुतं वर्धमानं भारतम् इदानीं 4 ट्रिलियन डॉलर प्राप्य जगतः चतुर्थं श्रेष्ठम् आर्थिकं राष्ट्रं भवत् अस्ति। अन्ताराष्ट्रिय धननिधिः दत्तांशान् आधृत्य भारतस्य आर्थिक शक्तिः 4 ट्रिलियन डॉलर अतिक्रान्ता इति वृत्तानि सूचयन्ति। परं भारत सर्वकारो वा विश्वस्य आर्थिक संस्थाः वा अधिकृत रूपेण एतं विषयं न प्राकटयति। सद्यः भारतं पंचम स्थाने वर्तते। भारतस्य आर्थिकता वर्धिता इति केंद्र सचिवः अर्जुन राम मेघवाल महाराष्ट्रस्य उपमुख्यमंत्री ख्यातोद्यमी गौतम अदानी इति आदयः सन्तोषं प्राकटयत्। भारतस्य आर्थिकता वर्षद्वयाभ्यन्तरे जर्मन देशस्य 4.3 ट्रिलियन, जापान देशस्य 4.4 ट्रिलियन डॉलर आर्थिकतां पृष्ठतो कृत्वा जगति एव तृतीयं स्थानं प्राप्स्यति इति गौतम अदानी अवोचत्। श्रोतारः अग्रे सरामः। गगने गहन वस्तु दर्शनम्। इम्फाल। सद्यः काले संघर्षेण पीडितस्य मणिपुर राजधानी इम्फाल नगरस्य विमानस्थानक समीपे गगने भानुवासरे निगूढ वस्तुनः सञ्चरणं दृष्टं। ड्रोन सदृशस्य अस्य प्लवनस्य भूमिकायां विमान सञ्चरणं 4 घण्टा कालं स्थगितम्। केषाञ्चन विमानानाम् आगमनं विरुध्य कोलकातां प्रति प्रेषितानि। ततः पुनः यत्किमपि वस्तु गगनाङ्गणे न दृष्टम् इति परितः प्रदेशानां गवेषणानन्तरं पुनः विमान सञ्चरणाय अवकाशः कल्पितः। श्रोतारः अग्रे सरामः। अक्षय नवमी। कार्तिक शुद्ध नवम्याम् अक्षय नवमी आम्ल नवमी वा इति व्रतम् आचर्यते। अस्मिन् दिने आम्लवृक्षस्य पूजा भवति। कार्तिक मासे आम्लवृक्ष पूजां तुलसी पूजां च कुर्वन्ति। विष्णोः प्रिय वृक्षः इति कारणात् आम्लवृक्षं पूजयन्ति। अस्मिन् दिने एव प्रथमयुगः सत्ययुगः आरब्धः। अतः सत्ययुगादि अक्षय नवमी वा अस्मिन् दिने दान धर्मादिकं कार्यं कुर्वन्ति। अक्षय नवमी आम्ल नवमी इति कथ्यते। इदं पर्व पश्चिम बंगाले जगद्धात्री नवमी इति आचर्यते। जगद्धात्रीं सत्तादेवीं पूजयन्ति। आम्लफलस्योपरि घृतस्य कार्पासवार्तिकायाः दीपं प्रज्वाल्य आर्तिक्यं कुर्वन्ति। आम्लफलम् आरोग्यवर्धकम् इति कारणेन इदम् उपयुज्य आहार पदार्थान् सिद्धं कुर्वन्ति। अस्मिन् वर्षे 21 नवेम्बर दिने पर्वेदम् आचरन्ति। श्रोतारः अग्रे सरामः।
दूरदर्शन दिनम नवेम्बर 21 दिनं विश्व दूरदर्शन दिनम इति षण्णवत्योत्तर नवदशतम वर्षात् आरभ्य आचरितुम् आरब्धं संयुक्त राष्ट्रं संघः दूरदर्शन दिनम् इति आचरितुम् अघोषयत्। इतोपि पूर्वं त्रीणि संयुक्त राष्ट्र दिनानि आचर्यमाणानि वर्तन्ते। एतानि विश्व मुद्रण स्वातंत्र्य दिनम्, दूरसंपर्क व्यवस्था तथा सूचना समाज दिनम्, विश्वास विश्वाभिवृद्धि सूचना दिनम् इति विश्वे बहवः दूरदर्शनम् एव दृष्ट्वा सूचनादिकं गृह्णन्ति। अतः विश्व दूरदर्शन दिनम् अपि संयोजितम्। श्रोतारा कन्या पितृत्वं खलु नाम कष्टम्, सद्भर्तृप्रतिपादिता कन्या न केवलं पितुः असोच्या भवति, सद्गृहिण्यपि भवति। सा राष्ट्रनिर्माणे सहाया सम्पद्यते। राष्ट्रनिर्माणं नाम सत्कुटुम्बकात् आरभ्य राष्ट्रपर्यन्तम् अविरतं क्रियमाणं श्रेष्ठं कर्म। गृहगृहिण्यो विषये पंचतंत्रे यदुक्तं तत् स्मर्यते। न गृहं गृहमित्याहुर्गृहिणी गृहमुच्यते, गृहं तु गृहिणीहीनं कान्तारादतिरेच्यते। गृहिणी पदं महत्तमं, यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इति आर्षदृष्टिः संस्कृति निर्माणे सर्वप्रथमा स्थिता तिष्ठति स्थास्यति च। एतत् सर्वं मनसि निधाय कन्या पितृत्वं विमृश्यते। कन्या एव गृहिणी इव च कन्या पितापि समाज निर्माणे राष्ट्र निर्माणे च यं भारं वहति सोऽस्ति श्लाघ्यः। कन्या पितुश्चिन्तनं कालिदासः सम्यक् अभिजानाति। अभिज्ञान शाकुन्तलस्य सूक्तिः यं पुनः पुनर्व्याख्याता स हृदयं लावण्य द्रव्येण सिञ्चति। अर्थो हि कन्या परकीय एव तामद्य सम्प्रेष्य परिग्रहीतुः, जातो ममायं विशदप्रकामं प्रत्यर्पितन्याशैवान्तरात्मा। अनुवर्तते अग्रे। धर्मो रक्षति रक्षितः, धर्मो विश्वस्य जगतः प्रतिष्ठा। धर्मस्य रक्षायै कृष्णो मानुषलोके अवततार। तेनैव उक्तं यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। धर्मः सर्वैरपि नानाविधो नुष्ठेयः। कश्चन मनुष्यः पुत्रः सन् माता पित्रोः सेवां करोति, पिता सन् पुत्रान् पालयति, भर्ता सन् भार्यां तोषयति, उपाध्यायः सन् शिष्यान् बोधयति इत्यादि। गृहस्थस्य अन्यो धर्मः, सन्न्यासिनस्त्वन्यो धर्मः, सर्वेषां समानाश्च केचन धर्मः। अहिंसा सत्यम अक्रोधः शौचमिन्द्रिय निग्रह इति जनाः धर्मः का इति न जानन्ति इति न जानन्ति, किन्तु नानुतिष्ठन्ति। कदाचित् लोभात्, कदाचित् भयात्, कदाचित् रोषात् अधर्मं कुर्वन्ति। एतन् मनसि धारयित्वा व्यासो महाभारते वदति। ऊर्ध्वबाहुर्वैरौम्येव न च कश्चित् शृणोति माम्, धर्मादर्थश्च कामश्च सधर्मः न सेव्यते। न जातु लोभान्न भयान्न कामात्, धर्मं त्यजेज्जीवितस्यापि हेतुः। अतः सर्व प्रयत्नेन मानवा धर्मं रक्षेयुः, अधर्मं परित्यजेयुः। धर्मस्य मतस्य च संबंधो नास्ति। नास्तिकमतानुसरन् अपि नास्तिक मतम् अनुसरन् अपि सत्यवादी
हिंसा दूरः माता पितृसेवी परोपकारी धार्मिक इत्युच्यते। आस्तिकः सन्नपि यः असत्यं वदति जीवान् हिंसति माता पितरो अवजानात् परोपकारी परापकारी अधार्मिक इति गण्यते। मुखे विभूषितम् ऊर्ध्व पुण्ड्रं वा धारयन् धर्मिष्ठ इति वक्तुं न शक्यते। करुणापूर्णो धर्मिष्ठः कष्टपीडितान् दृष्ट्वा यस्य हृदयम् आर्द्रं भवति यस्य करो दीनानां साहाय्यं कुरुतः स धर्मिष्ठः धर्म एव हतो हन्ति धर्मो रक्षति रक्षितः। श्रोतारः अग्रे सरामः। ओम नित्यतृप्ताय वासुदेवाय नमः। हरः गीता संदेशः भक्त्या समर्पितम् किंचित स्वीकरोति परेश्वरः नित्यतृप्तो हि भगवान् गीताचार्यम् अहं भजे। ईश्वर स्वभक्तेन भक्त्या समर्पितं किंचिदपि स्वीकरोति यतो हि भगवान् नित्यतृप्तो ननु भक्तेर्मूल्यम् अत्र विद्यते। भक्तेर्मूल्यम् अत्र विद्यते। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अस्नामि प्रयतात्मनः। भक्तः मह्यं भक्त्या पत्रं पुष्पं फलं जलं वा प्रयच्छति चेत् भक्त्या समर्पितं तदहं सन्तोषेण स्वीकरोमि। भक्त भगवतो सह संबंधः तु भक्त्या एव विना धनं सौन्दर्यम् आरोग्यम् अधिकार विद्या बुद्धि विना नित्य तृप्तः सदानंद स्वरूपी भगवान भक्ति मात्रम् इच्छति। भक्तिर्नाम प्रीतिः सर्वपदार्थानां लोके मूल्यं कर्तुं शक्यते परं प्रीतेः तु मूल्यमेव नास्ति नाम तद् अमूल्यं। भगवतो आवश्यकी नैजा प्रीतिः अहितम् अमृतमपि विषाय। भगवती प्रीत्या पत्रं नाम तुलसी दलम् एकम् अर्पितः चेदपि एकं तुलसी दलम् अर्पितं चेदपि अलम् एकं पुष्पम् अपर्याप्तं फलेन एकेन अलम् चषकजलेन अभिषेकेण अलम्। अद्य भगवते यत् दद्मः इति न मुख्यं कथं समर्पयाम इति मुख्यं। भक्तो भगवते यत्किमपि समर्पयति चेदपि तत्सर्वम् एतस्मै दत्तवान् कः भगवान् एव। भगवता एव दत्त सम्पत् भगवते एव समर्पिता चेत् अलम् भक्त्या अत्र भक्तेर्मूल्यं न तु वस्तुना। श्रोता अग्रे सरामः। मित्राणि अद्यतनीया वार्ता समाप्यते अत्रैव। मिलामः श्वः पुनः अभिनववार्ताभिः सह। तावत् मङ्गलं भवतु। जयतु संस्कृतं जयतु भारतम्। नमो नमः।